द्वाविंशोऽध्यायः श्री सद्गुरुर्वाच तभोधना ब्राह्मणाश्च क्षत्रियाश्च यशोधनाः वैष्णवानां विरहितानां श्रीवनस्य रजोधनं नृत्यन्ति न मुकुन्देन गोलोके रासमण्डले गोपिकानां चन्दनेन सञ्जाता श्वेतमृत्तिकाया तयैव वैष्णवो नित्यम् ऊर्ध्वपुण्ड्रं वहे शुभं केशवादीनि नामानि द्वादशाङ्गेषु कीर्तयन् गोपी चन्दनमित्येतत् श्रीवनस्य रजस्मृतं यस्य धारणमात्रेण य प्रीणाति भगवान् हरिः ब्रह्मादयोऽपि वाञ्छन्ति श्रीवनस्य रजःसदा यद्गोविन्दपदाम्भोज दिव्यसौरभसंयुतम् उद्धव प्रमुखा भक्ताः त्रिणीकृतजगत्त्रयाय बृन्दावनरजो नित्यं वहन्ति शिरसा शुभम् आसीत् बृन्दावने कश्चित् घनानन्द इति श्रुतः दृढवैराग्यसंयुक्तः कृष्णकीर्तनतत्परः कौपीनाच्छादनपरो वृक्षमूलकृदासनः फलमूलाशनो नित्यं कृष्णध्यानपरायणः समनिन्दास्तुतिर्धीरः समदुःखसुखो महान् श्रीकृष्णनामरसिको विमुखो लोकवेदयोः कौपीनं जपमालाञ्च गोपीचन्दनमेव च कांस्यतालं विना तस्मिन् नास्ति चान्यत् धनं बतय कदाचित् यवनादुष्टाः प्रविश्य यमुनावनं बलादेव धनं जगुरुः साधूनां व्रजवासीनां सर्वेऽपि यवनैर्दुष्टैः ताडितास्तर्जितास्तथा इतस्ततो दुद्रुवुष्य त्यक्त्वा गेहं धनं श्रियम् एवं समाकुले तस्मिन् यमुनातीरकानने क्वचिन्नीपतरोर्मूले घनानन्दो वसत्तदा तम् उपागत्य सक्रोधं तज्जयं यवनाधिपः धनं देहीति उवाचापि नृशंस चरित स्वयं घनानन्दश्च सहसा स्मितपूर्वम् अभाषत धनं मम गृहाणेति दत्त्वा सर्वोत्तमं रजः कुपितो यवनश्चापि खड्गम् उद्यम्य बहुनाय इयेष तत्करं छेत्तुं पूतं श्रीवनरेणुभिः तावत् तस्यैव गलितः कराग्रात् खड्ग उत्तमः चिच्छेद विपुलं कण्ठं रत्नमाला विभूषितं सद्यः पपात यवनो धरण्यां गतजीवितः अन्यै प्रदुर्दुर्भीता म्लेच्छा वैष्णवतेजसा अपराधकृतो नूनं वैष्णवेषु दुरात्मभिः अचिरेणैव कालेन ह्यात्मनाशाय कल्पते जीवन्मुक्तं महात्मानं भरतं हन्तुमुद्यताः स्वयमेव विनष्टास्ते स्वपापेनैव केवलं प्रह्लादं भगवद्भक्तं हन्तुमिच्छन्महासुरः बहून् उपायान् कृत्वापि विनष्टः स्वयमेव हि व्यर्थमेव कृतक्रोधः चाम्बरीषे महात्मनि अवाप परमं दुःखं दुर्वासाश्च महामुनिः पदा सन्ताडयन् भक्तं महात्मानं विभीषणं वरोन्मत्तो दशग्रीवो गतप्राणः पपात च साधुवृत्तं च सुग्रीवं वञ्चयन् भ्रातरं तथा बाणेन एकेन निहतो वाली
कोसलभूपते सहस्रभुजयुक्तोऽपि कार्तवीर्यस्तथार्जुनः कृत्वा पचारं विप्राणां रामेण निहतो इति अपराधं विधायैव पाण्डवेषु महात्मसु स्वयमेव विनष्टास्ते सर्वे दुर्योधनादयः साधूनां यादवानां च हिंसया कुपितेन वै कृष्णेन निहतः कंसः सामात्यबलवाहनः साक्षात् विष्णोः पार्षदौ च वैकुण्ठभुवनस्थितौ भक्तापराधमात्रेण प्रापतुः दैत्यजन्म च बहुना किं वैष्णवेषु पक्षपातेन माधवः आविर्भवति गोविन्दो दुष्टान् शिक्षयितुं मुहुः प्रायश्चित्तानि सन्त्येव दुष्कृतानामशेषतः किन्तु भक्तापराधस्य प्रायश्चित्तं न विद्यते सहदे भगवान् विष्णुः अपराधान् सहस्रशः आत्मने कल्पितां भक्तैः ज्ञानतो अज्ञानतोऽपि वा अपराधान् न सहते भक्तेभ्यः कलितान् कलैः भक्तानां रक्षणायैव ध्रियते चक्रमुत्तमम् श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द इति श्री श्रीकृष्णप्रेमि महाप्रभुविरचिताय श्रीवैष्णवसंहितायां षष्ठभागे घनानन्दचरितं नाम द्वाविंशोऽध्यायः जय बोलो प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।